गंगे च यमुनैश्चैव गोदावरी सरस्वती नर्मदा सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। श्रीरमणेश्वर स्वामी देवताभ्यो नमः। गंगास्नानं समर्पयामि। ओम निर्भक्तिरेव संपर्क परमानंद संभवम् तस्मै श्री चरणाध्याय पाद्यं सृजाय कल्पयन् श्री शिवलिंगमूर्तये नमः। पादयोः पाद्यं समर्पयामि। तापत्रयहरदिव्यं परमानन्दलक्षणं तापत्रय विनिर्मुक्त्यो तवार्घ्यं कल्पयाम्यहम्। अर्घ्यं समर्पयामि। वेदानपि वेदाय देवानां देवतात्मने आचमनीयं कल्पयामि। शुद्धानां शुद्धहेतवे आचमनीयं समर्पयामि। सर्वकालस्य हीनाय परिपूर्णं सुखात्मने मधुपर्कं महादेव कल्पयामि। प्रसीद मे मधुवातारुतायते मधुक्षरन्ति सिन्धवः मादीर्नशन्तोषधीः मधुनक्तमतोषसो मधुभक्त्वाभिमृजः मधुद्योनस्तुहर्पिता मधुमानो वनस्पतिः अस्तु सूर्यः माद्विर्गावो भवन्तु नः। मधुपर्कं समर्पयामि। पंचामृताभिषेकपूजाम् आचरिष्ये। आप्यायस्व समेतो ते विश्वतः सोमऋष्ण्योः भवावायस्य सङ्गतये क्षीरेण स्नापयामि। तिरुमलेश्वर स्वामी देवताभ्यो नमः। आप्यायस्व समेतो ते विश्वतः सोमऋष्ण्योः भवावायस्य सङ्गतये क्षीरेण स्नापयामि। दरिद्रावण्णो अकारिशं तीक्ष्णो विश्वस्य वाजिनः स्फुरविलोकानोत्तरम् आयुरं यथार्चतो स्नापयामि। वेदानपि वेदाय देवानां देवतात्मने आचमनीयं दरिद्रावण्णो अकारिशं जिष्णो रश्वस्य वाजिनः सुरभिनो मुखाकरत्रण आयुरं शिशार्षिषत्नास्नापयामि। शुक्रमसि ज्योतिरसि देवोऽसि देवो व सवितोत्पुनः क्वचिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः घृतोदकेन स्नापयामि। मधुवातारुतायते मधुक्षरन्ति सिन्धवः मादीर्नशन्तोषधीः मधुनक्तमतोषसो मधुभक्त्वाभिमृजः मधुद्योनस्तुहर्पिता मधुमानो वनस्पतिः अस्तु सूर्यः माद्विर्गावो भवन्तु नः। मधुना स्नापयामि। स्वादुर्भवस्य दिव्याय जन्मने स्वादुर्मित्राय समेतु नाम्ने स्वादुर्मित्राय वरुणाय वायुवे बृहस्पतये मदमदाभ्यां शर्करोदकेन स्नापयामि। प्रखाव्यमृषणेयो ब्रुवाणो देवानदिवृत्ति महिषाचलबन्धत्वा पदावरोऽभ्यन्तिरेवं कदलीफलरसेन स्नापयामि। प्रदश्विनं पावमानं धियसा धरीमणिं प्राणमज्जिन्तेर्वेदसां द्राक्षारसेन स्नापयामि। आक्रान् समुद्रं प्रथमे विदवयन् प्रजाभुवनस्य राजा ऋषपवित्रिम् अधिसुवान हिन्दुः कपितरसेन स्नापयामि। असृजता प्रवाजेन शुक्रासो वीरयाशवः खर्जूररसेन स्नापयामि। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम्
ऊर्वारुकविभवन्दनां मृत्योर्मुक्षीयमामृतात्वम् ऊर्वारुकरसेन स्नापयामि तिरुमल्लेश्वर स्वामी देवताभ्यो नमः पंचामृताभिषेक पूजां समर्पयामि अतंगन्यासः अग्निहोत्रात्मने अंगुष्ठाभ्यां नमः दर्शपूर्णमासात्मने दर्शिनेभ्यां नमः चातुर्मास्यात्मने मध्यमाभ्यां नमः निरूढवशुबन्धात्मने अनाभिकाभ्यां नमः ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः सर्वकृत्वात्मने करतलदर्शाभ्यां नमः अग्निहोत्रात्मने हृदयाय नमः दर्शपूर्णमासात्मने शिरसे स्वाहा चातुर्मास्यात्मने शिखाय वशम् निरूढवशुबन्धात्मने कवचाय घम् ज्योतिष्ठोमात्मने नेत्रत्रयाय वषटो सर्वकृत्वात्मने अस्त्राय वषटो ॐ भूर्भुवस्वरोमिति दिग्बन्धः ध्यानम् तिरुमल्लेश्वर स्वामी देवताभ्यो नमः नवधान्याभिषेक पूजां करिष्ये सूर्यग्रहस्य सूर्यग्रहाराधने विनियोगः सूर्यग्रह पूजां आचरिष्ये चन्द्रग्रहाराधने विनियोगः चन्द्रग्रह पूजां आचरिष्ये अंगारकग्रहाराधने विनियोगः अंगारकग्रह पूजां आचरिष्ये बुधग्रहाराधने विनियोगः बुधग्रह पूजां आचरिष्ये बृहस्पति ग्रहाराधने विनियोगः बृहस्पति पूजाचरिष्ये शुक्रग्रहाराधने विनियोगः शुक्रग्रह पूजां आचरिष्ये शनिग्रहाराधने विनियोगः शनिग्रह पूजां आचरिष्ये राहुग्रहाराधने विनियोगः राहुग्रह पूजां आचरिष्ये केतुग्रहाराधने विनियोगः केतुग्रह पूजां आचरिष्ये तिरुमल्लेश्वर स्वामी देवताभ्यो नमः नवधान्याभिषेक पूजां समर्पयामि ओम नमस्ते अस्तु भगवन् विश्वेश्वराय महादेव त्र्यंबकाय त्रिपुरांतकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकंठाय मृत्युंजयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो यज्ञबाहुवे सेनाम्ने दिशांच पतये नमो नमः वृक्षेभ्यो हरिकेशेभ्यो पशूनां पतये नमो नमः सस्पिञ्जराय तिषीमते बद्धीनां पतये नमो नमः बर्दुष्याय विव्याधिनव्याधिनीनां पतये नमः उपकुवाय निषङ्गिने स्तेनानां पतये नमो नमः निषङ्गिणैषुधिमते तस्कराणां पतये नमो नमः वञ्चते परिवञ्चते स्थायूनां पतये नमः निचेरवे परिचराय कुलानां पतये नमो नमः स्वर्गाभिभ्यो जिगागुं सद्यो मुष्टदां पतये नमः सिमद्यो नक्षत्ररद्र प्रकृन्तानां पतये नमः उष्णीषिणे गिरिचराय कुलञ्चानां पतये नमः ऋषिवृद्ध्यो धन्वायुभ्यश्च वो नमो नमः नमः सहमानाय निर्व्याधिनव्याधिनीनां पतये नमः ककुभाय निषङ्गिणे स्तेनानां पतये नमो नमः नमो निषङ्गिणैषुधिमते तस्कराणां पतये नमो नमः वञ्चते परिवञ्चते स्थायूनां पतये नमः निचेरवे परिचराय कुलानां पतये नमो नमः
प्रकाविभ्यो दिगागुं सद्यो अष्टधां पतये नमो नमः सिमद्यो नक्षत्ररुद्रप्रकृतानां पतये नमः उष्णीषिणे गिरिचराय पुलञ्चानां पतये नमः इषुभ्यो धर्मायुभ्यश्च वो नमो नमः अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमो व्याधिनेभ्यो विद्युभ्यो नमो नमः युगणाभ्यश्च वो नमो नमः कृत्सेभ्यो कृत्सपतिभ्यश्च वो नमो नमः रातेभ्यो रातपतिभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमः विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः क्षुल्लकेभ्यश्च वो नमो नमः रथेभ्यो रथपतिभ्यश्च वो नमो नमः अश्वेभ्यो अश्वपतिभ्यश्च वो नमो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो रुद्राय च भीमाय च नमो अग्रे च धूरे वधाय च नमो अन्ते च नीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः श्रीत्याय च भोल्याय च नमः पार्याय च वाद्याय च नमः प्रकरणाय चोत्तरणाय च नमः सौतर्याय च लाज्याय च शक्त्याय च फेन्याय च नमः सिकत्याय च प्रभात्याय च नमः श्रोत्रस्याय च दिव्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्ययाय च परजाय च नमो जगन्याय च भुज्याय च नमः सोऽध्याय च प्रतिशर्याय च नमो याम्याय च क्षेम्याय च नमो ऊर्वर्याय च कल्याय च नमः योग्याय च वस्वन्याय च नमो वन्याय च गच्छाय च नमः श्रवाय च प्रतिश्रवाय च नमो आश्वशेषाय च सुरदाय च नमः शूराय च वविन्धने च नमो वर्मिणे च वरोदिने च नमो भिल्विने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो धुर्भुभ्याय च हनन्याय च नमः विष्णवे च प्रमुदाय च नमो धूताय च प्रहिताय च नमो निषङ्गिने च धीशूमदे च नमः स्तुत्याय च श्रुतन्वने च नमः स्तुत्याय च पट्याय च नमः काट्याय च नीट्याय च नमः सोग्याय च सरस्याय च नाट्याय च वैशन्त्याय च नमः कोप्याय च वट्याय च नमः वश्याय च वश्याय च नमः मेघ्याय च विद्युत्याय च नमो युद्ध्याय च तप्याय च नमो वाक्याय च यज्ञाय च नमो वास्तव्याय च वास्तुकाय च नमः सोमाय च रुद्राय च ताम्राय च रुणाय च नमः शृंगाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वधाय च धूरे वधाय च नमो अन्ते च हनीयसे नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः श्रीत्याय च कोल्याय च नमः पार्याय च वाद्याय च नमः स्वकरणाय च उत्तरणाय च नमो आतर्याय च लाभ्याय च नमः श्रीत्याय च फेन्याय च नमः सिकत्याय च प्रभात्याय च नमो हिरण्याय च प्रपत्याय च नमः किंशिलाय च क्षेणाय च नमो अक्किदते च प्रक्किदते च नमो वक्किरिकेभ्यो देवानागं हृदयेभ्यो नमो विच्छिन्नकेभ्यः नमो विच्छिन्नकेभ्यः नमामि वक्तेभ्यः द्रावे अन्धसस्पते दरिद्रं नीललोहितम् येषां पुरुषाणां यशस्सूनामाभिर्भावेश किञ्चनामवतम्
या ते रुद्रशिवासनो शिवा विश्वावेशसे शिवा रुद्रस्य वेशसिं दयानं रुणजीवसे इमागं रुद्राय तपद्भिनक्षेद्वीराय नमः विधेमतिम् ईर्चन्द्रयोर्जमनुजायते पिता तदश्रावरुद्रप्रणीतो मानो महान्तमुतमानो अक्षतं मानो उक्षन्तमुतमानो उक्षितम् मानोदीपितं मोदमातरं प्रियानास्तोऽहं रुद्ररीशा मानुस्तोके महे मानायुषि मानो गोषु मानो अश्वेषु रीरिषाहं वीरान् मानो रुद्रमामितो भद्रन्त विश्वन्ता नमसा विधेमतिम् आरात्ते गोग्नमुतपूरुषेक्षेक्षेद्वीराय सुम्नमस्मीते अस्तु सहस्राणि सहस्रशो यदि भूम्यां येषागं सहस्रयोजने वदन्मानि जन्मसिम् अस्मिन् मुभद्रन्त भवाघटिं नीलग्रीवाशिकण्ठदक्षमाचराहं नीलग्रीवाशिकण्ठादिवरुं रुद्रौपश्रिताहं ये रुक्षेण सस्पिञ्जरा नीलग्रीवा विलोहिताहं ये भूतानाविलासकपर्दिनहं ये अन्येषु विद्यन्ते पात्रेषु पिबतो जनानां ये पदां पतिरक्षैलभृतायुधः ये तीर्थानि प्रकारन्ते सुखावन्तो निषङ्गिणः या एतावन्तश्च रुद्रो विजस्तिरे तेषागं सहस्रयोजने वदन्मानि जन्मसि नमो रुद्रेभ्यो पृथ्वीनान्तरिक्षेति विद्दश प्राचीरदश दक्षिणादशं मृडयन्ति देहं वेष्टिं पेयं भेददामिनीम् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् ऊर्वारुकमिहवन्दनां मृत्योर्मुक्षीयमामृतात् एते सहस्रमैषं पाशा मृत्योर्मध्याय हन्तव्यम् तान् यज्ञस्य माया सर्वावयजामहे मृत्यवे स्वाहा ओम नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवोऽहं मृत्युर्नश्यताम् आयुर्वर्धताम् ओम शान्ति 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 ओम अग्नाविष्णो सजोषसेवा वर्धन्तु वाङ्गिरहम् धूम्ने वाजे विराजतं वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रचितिश्च मे भीतिश्च मे कृतश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे अपानश्च मे व्यानश्च मे सुक्ष्च मे चित्तं च मे अधीतं च वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मे ओजश्च मे सहश्च मे आयुश्च मे जरा च मे आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे अङ्गानि च मे अस्त्राणि च मे परोगुंसि च मे शरीराणि च मे एका च मे त्रिशश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकात्रिंशतिश्च मे वाजश्च प्रसवश्च भुवनाधिपतिश्च ओम मधुजनिष्ये मधुवरिष्यामि मधुमतिं देवेभ्यो पितरो वदन्तु ओम शान्ति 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 अरहतो सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शान्ति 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 पंचब्रह्म मंत्रेण सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भवस्वरान् भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठा
नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः कलविकर्णाय नमो भलाय नमो भलप्रमथनाथाय सर्वभूताय पनाय नमः अघोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो सर्वेभ्यो नमस्ते अष्टरुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्म शिवो मे अष्टसदाशिवो ॐ शान्ति शान्ति शान्तिः पार्वता देवी देवताभ्यो नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी गौरी नारायणी नमोऽस्तुते पार्वता देवी देवताभ्यो नमः महारुद्राभिषेकपूजां समर्पयामि श्रीगुरुवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्ते नमोऽस्तुते वागर्ताविव सम्पृक्तौ वागर्तस्प्रतिभक्तये जगत्पितरो वन्दे पार्वती परमेश्वरो तिरुमलेश्वर स्वामी देवताभ्यो नमः महारुद्राभिषेकपूजां समर्पयामि तिरुमलेश्वर स्वामी देवताभ्यो नमः परमेश्वरा प्रीत्यर्थे महारुद्राभिषेकपूजां समर्पयामि भस्मं धारयामि गन्धं धारयामि अक्षतां धारयामि ॐ त्रिदलं त्रिगुणाकारं त्रिनेत्रं तत्यायुधं त्रिजन्मपापसंहारं एकबिल्वं शिवार्पणम् तिरुमलेश्वर स्वामी देवताभ्यो नमः बिल्वदलं समर्पयामि तिरुमलेश्वर स्वामी देवताभ्यो नमः परमेश्वर प्रीत्यर्थे महारुद्राभिषेकपूजां समर्पयामि कर्पूरनीराञ्जनं दर्शयामि आचमनीयं समर्पयामि देवताभ्यो नमः कदलीफलनैवेद्यं निवेदयामि नैवेद्यान्तराचमनीयं समर्पयामि तिरुमलेश्वर स्वामी देवताभ्यो नमः नमस्कारं करोमि।